नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं धर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि। अवतं मामवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्। अवपश्चात्तात् तव पुरस्तात् तवोत्तरात्तात् तव दक्षिणात्तात् तव चोर्ध्वात्तात् तवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। तं वाङ्मयस्त्वं चिन्मयः तमानन्दमयस्त्वं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं पत्तो जायते सर्वं जगदिदं पत्तस्तिष्ठति सर्वं जगदिदं तैलयमेष्यति सर्वं जगदिदं तयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण दित्तम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् मकारो मध्यं रूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धि सैषा गणेशविद्या गणकऋषि निच्युद्गायत्री छन्दः गणपतिर्देवता। गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रञ्चवरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो नमो गणपतये नमः। नमः नमस्ते अस्तु लम्बोदराय एकदन्ताय।
विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः।